परम पूज्य श्री स्वामी सहजानंद तीर्थ महोदयानां दिव्याशीः सर्वे जनाः प्राप्तुं परमेश्वरम् आत्मनः किमिति मार्गमन्विष्यति तस्य तस्मिन् मार्गे एव परमेश्वरः अनुग्रहं ददाति। मनुष्याणां भौतिकप्रपञ्चविषये लौकिकज्ञानं बहुधा वर्तते, तदैव ज्ञानम् ईश्वरमुद्दिश्यापि। एतद्विषयग्रहणाय अहं कानिचित् दृष्टान्तराणि दास्यामि। मानवः परमेश्वरं प्रियः इव वा मित्रम् इव पिता इव माता इव वा कुमारः इव वा पुत्रिका इव वा मत्वा पूजयति। एतावत् अंशाः बहुदृश्यते महाभारते। तदैव भिन्नभावाः मानवसम्बन्धिनाम् अपि उत्पाद्य भावयन्ति मानवाः। एकः परमेश्वरम् आत्मनः शत्रुवत् मत्वा रणभूमौ तं जेतुमिच्छति। भागवते कंसः शिशुपालः तदाविधमानवाः एव। कोऽपि बलवान् भगवान् इव मत्वा पूजयति जेतुं तस्य शत्रुम् अपि सुलभतया। रामायणे सुग्रीवः रामं पूजनमपि एतदेव। इत्थम् एकः ईश्वरं ब्रह्मज्ञानदायिनं गुरुम् इव चिन्तयित्वा पूजां करोति। अपि च कानिचित् सन्दर्भेषु देवं शक्तिसामर्थ्यं सहित यवनः वा रागदायिनी माता वा पिता वा सहोदरी वा मन्यते। एते सर्वे कानिचित् निदर्शनानि एव। एतावता अपि च भागवतम् अनेकविधैः मानवाः पूजयति। अधुना सहस्रशः मानवाः पृथिव्याः उपरि जीवन्ति। सहस्रशः गच्छन्ति, सहस्रशः प्रभवन्ति। अनन्तमनुष्याणां भगवद्विषये भिन्नाभिप्रायाः सन्ति। मनुष्याणां भगवद्विषये यदा भावः तदैव स भगवान् तस्मै आशीः प्रदास्यति। यदा मानवः भगवतः अनुग्रहं प्राप्नोति तदा तस्य मनः निर्मलत्वमाप्नोति। अपि च सः मानवः तस्यान्तरे एव आनन्दमनुभवति। यस्मिन् चित्ते निर्मलानुभूतिः प्रारभ्यते तदा अन्तरे स्थित आत्मन् अथवा परब्रह्म स्वस्य रूपवीक्षणमनुभवति। एषा निर्मलचित्तावस्था एव योगमार्गाणामन्तस्थानः। इतः जीवनस्य कैवल्यप्रस्थानम् आरभते। जीवः मोक्षप्राप्ताय अन्तिमप्रस्थानं प्रारम्भः इहैव। योगक्रिया इहैव आरभ्यते। सर्वे योगशक्तिनियमाः केवलं चित्तशमनायैव वर्तन्ते, परन्तु चित्तशुद्ध अनन्तरं जीवात्मस्य मोक्षसाधनं केवलं परमात्मस्याधीने एव भवति। अतः भागवते आत्मनिवेदनम् अन्तिममार्गः। मानवः कैवल्यप्राप्तये वरयति मार्गं केवलम् एकं कार्यसाधनमेव तत्, किन्तु न सर्वमेतत्। तस्मिन् मार्गे द्योतकानि अनुभवाः अपि तस्यैव। किन्तु नरः नरजातिसम्बन्धेन स धार्यते अनेकगुणाः यदा सः नरैः इव। अनेकगुणाः अनेके नरेषु सङ्ग्रहेण दृश्यन्ते। तदा एव सर्वे नराः पश्यन्ति अनुभवाः यदा अन्यः। अनेकानुभवातया अनेक योगसिद्धान्तमार्गाः आविर्भवन्। योगमार्गाणां सिद्धान्तानाम् अपि भिन्नत्वेन रचना कृतं मानवमानसिकस्थितिमनुसृत्य। योगमार्गं को वा भवेत् तत् केवलं मोक्षसाधनायैव। मानवस्य जीवनहेतुः जीवात्मानं परमात्मया सम्मेलनाय भवति। तस्यावसरशरीरनिर्माणं भगवान् केवलं मानवानामेव कृतवान् विहाय सर्वभूतान्। अस्मिन् लोके द्रष्टव्यं सर्वं माया एव। अयम् एकं चलनचित्रं यत् संवरणोऽपि दृश्यते। केवलमशक्तभ्रम एव सत्यमिव दृश्यते। कालातीतेन अयं भ्रमः नश्यति। साधनाय गुरोः कृपा आवश्यकः। दीर्घकालसाधनात् भ्रमः किञ्चित् किञ्चित् विनश्यति। स्वस्य आत्मदर्शनः अन्तरे एव अवगतो भवति। आत्मसाक्षात्कारानन्तरं मानवः परब्रह्मणः स्वरूपं जानाति। प्रतिमानवः
स्वस्य प्रयत्नेन विश्वे भौतिकमानसिकशक्त्यौ नियन्त्रणाय सामर्थ्यः भवति, अद्वैतानुभूतिः प्राप्नोति। आत्मसाक्षात्कारप्रयत्नविमुखता ज्ञानमेव भवति। आत्मसाक्षात्कारप्रयत्नमेव मानवजीवनस्यार्धः। किन्तु मानवस्य साधारणजीवने प्रापञ्चिकसमस्याविर्भावने एव दृष्टिः अन्तः न प्रविश्यति। मोक्षमार्गे गच्छतः प्रतिमानवः अवश्यं भौतिकसन्दिग्धी अनुभूज्याः, तदा एव आत्मा अन्तः प्रवेशितुं योग्यता प्राप्नोति। मानवाः आनन्दमनुभवन्नेव आत्मसाक्षात्कारं वाञ्छति। यः कटुगुलिका इव आत्मसाक्षात्कारं भक्ष्यति तस्यैव भगवतः अनुग्रहः प्राप्नोति। मानवः जीवने वृत्तिरीत्या वा धनरीत्या वा किमपि न साधयित्वा पराजितः इति शोकेन परितप्तति। तदा मनः आत्मपक्षे गत्वा आत्मसाक्षात्कारप्राप्तये कृषिं कारयेत्। तदा आत्मसाक्षात्कारे मानवः विश्वे भौतिकमानसिकशक्त्यौ विश्वे साधयित्वा आनन्दं प्राप्नोति। यो स्वस्य भौतिकपराजयं जयः इव परिवर्तयते सः एव भगवतः अनुग्रहः प्राप्तः इव कथ्यते। एषः अनुभवः पृथिव्यां समस्तमातारः प्राप्नोति। मानवाः परमेश्वरं विमृश्य नास्तिकत रुग्मतेन चरन्ति। तस्मै कदा किं गुलिकां दातव्यम् इति स परमेश्वरः जानाति। कुण्डलिन्याः जागृतावस्थेन मनस्योपरि प्रभावः पतति। तत्प्रभावः मनस्याः मापनं करोति। तत् मनोयोग दत्वा कार्याचरणाय जागरूकतामपि ददाति। एषः ग्रन्थकर्ता श्रीनिवासुलु कुण्डलिनी जागरणफलितानि बहु विशदेनोक्तवान्। तस्य अनुभवाः क्रमेण चिरिक्तं वा नवोति शङ्का नावश्यकः, किन्तु अनुभवपरिसमाप्ते एव लिखितवान् सः। अस्मिन् ग्रन्थे सर्वे विषयाः रचयितस्यानुभवाः एव न चर्चनीयांशाः। मानवजीवनसम्बन्धितप्राथमिकप्रश्नानां समाधानानि बहुविघ्नतया दत्तवान् ग्रन्थकर्ता। श्रीनिवासुलु यदा स्वस्य अनुभवान् विशदयति तदा तेषु शास्त्रोल्लङ्घनं भवत्यपि तान् न चर्चनीयाः स्वान् भवेत्। एतत् ग्रन्थं स्वार्थरहितेन मानवहितायैव रचितवान् ग्रन्थकर्ता। श्रीनिवासुलु अनेकवारान् मां मिलित्वा ग्रन्थस्य औन्नत्यविषये वा दोषरहिताय वा मम आदेशान् स्वीकृत्य ग्रन्थरचनाम् औन्नत्यं कृतवान्। अस्मिन् सुविशाले विश्वे सर्वेषां प्रकम्पनानां विषये विश्वशक्तिः जानाति, यतो सा विश्वशक्तिः स्वयं प्रकम्पनाः एव भवति। भूयोऽपि अहमेकं वक्तुमिच्छामि। न लिखितमयं ग्रन्थो मेधोपरविवादाय रचयितस्य माध्यमं विश्वशक्तिरनुभावनम्। ग्रन्थस्य सर्वे विषयाः नानूतनाः, सहस्रवर्षेभ्यः प्राचीनग्रन्थविषयाः एव। ग्रन्थकर्ता स्वस्य अनुभवाः ग्रन्थे निक्षिप्तवानिति ममाभिप्रायः। पराशक्तिः स्वयमेव कर्ता ग्रन्थमे तत् लिखितव्यम्। छिण्ड्येत् सर्वबन्धनान् नास्तिकतां च नाशयेत्। ग्रन्थमे तदमनुष्याणां मोक्षकामं सुवर्णयेत्। दहत्यज्ञानलोचनं ममाकाङ्क्षेति सर्वदा। श्री स्वामी सहजानंद तीर्थ।